ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात्। श्रीलक्ष्मी हयग्रीवसहस्रनामस्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्शतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। श्रीकाश्यप उवाच तात मे श्रीहयग्रीव नाम्नां साहस्रमुत्तमम् अध्येतुं जायते काङ्क्षा तत्प्रसीद मयि प्रभो इति पृष्टस्ततोवाच ब्रह्मा लोकपितामहः। श्रेयसामपि च श्रेयः काश्यपेह विशाम्पते अमद्याविहितं पापं मूलतो हि विनश्यति। रहस्यानां रहस्यं च पावनानां च पावनम् प्रायश्चित्ते कृते तस्य कर्ता न निरयी भवेत्। कामदस्तु कृते पापे प्रायश्चित्तशतेन च तन्न नश्यति तत्कर्ता व्यवहार्यस्तु जायते। एवं दुरपनोदानां बुद्धिपूर्वमहांहसाम् आवर्जनकरानामप्यन्ते निष्कृतिरीरिता। प्रणम्यमानसदया मन्त्ररत्नानुकीर्तनम् हंसनाम सहस्रस्य पठनं शिरसान्वहम् प्रणम्य भगवद्भक्तपादोदकनिषेवनम् तदेतत्त्रितयं सर्वपापसङ्घातनाशनम् इतीतं परमं गुह्यं हंसो हयशिरो हरिः। वेदोपदेशसमये मां निबोध्योपतिष्ठवान् अनेन मन्त्ररत्नेन महाश्वशिरसो हरेः। सहस्रनामभिस्तुल्या निष्कृतिर्नेतरां हसाम् अनन्यभगवद्भक्तपादोदकनिषेवनम् एतद्वयोपदेशाङ्गम् आदौ स्वीकार्यमिष्यते इत्युक्त्वानन्दगरुडविश्वक्सेनपदोदकम् आदौ मां प्राशयन्नन्दे परिशुष्कीकृतां हसे। आत्मनो नाम साहस्रं शर्षिच्छन्दोदिदैवतम् सन्न्यासमुद्रिकोपेदं मह्यं साङ्गमुपादिशत्। यथावत्तदिदं वत्स दद्यां ते शृणु तत्त्वतः यत्प्राप्याद्यन्त्यगीवृत्तिनिवृत्त्या मोक्षमेष्यति। हयास्य नाम साहस्रस्तोत्रराजस्य वैभवम् ऋषिः श्रीमान् हयग्रीवो विद्यामूर्तिः स्वयं हरिः। देवता च स एवास्य छन्दोनुष्टुपिति श्रुतम्। हंसोऽहमित्येते बीजं शक्तिस्तु कीलकम्। हंसीं हंसोऽहमित्येते प्राग्जप्यामनवस्त्रयः। एकैकस्य दशावृत्तिरिति संख्या विधीयते।
प्रणवत्रयमस्त्रम् स्यात् कवचम् श्रीश्रियो भवेत् श्रीविभूषण इत्येतत् हृदयम् परिकीर्तितम् परो रजाः परम् ब्रह्मेत्यपि योनिरुदाहृता ध्यानम् विद्यामूर्तिरिति विश्वात्मेति च कथ्यते विश्वमङ्गलनाम्नोऽस्य विनियोगो यथा रुचि भ्रूनेत्रश्रोत्रनासाहण्वोष्टतालूदरे क्रमात् षोडशस्वरविन्यास दक्षिणारम्भमिष्यते जिह्वातलेऽपि तन्मूले स्वरामन्त्यौ च विन्यसेत् तथा तालुद्वयन्यासम् शगामस्तु परित्यजेत् अयम् हि विद्या कामानामाद्यस्त्वन्यफलैषिणाम् दोपसत्यङ्गुलिशीर्षे वर्गान् कचटतान्यसेत् पार्श्वयोस्तु बभौ पृष्ठोदरयोस्तु बभौ न्यसेत् मकारम् हृदयेऽन्यस्य जीवे वा पञ्चविंशके नाभिपायूदरे गुह्ये यरलवान्निनिचिष्पेत् शशौ कुण्डलयोः शीर्षे हारे च कटिसूत्रके सहौ हृदब्जे हार्दे च लमापादशिखम् न्यसेत् क्षम् च शीर्षादिपादान्तम् मातृकान्यास एष तु अस्य श्रीहयग्रीवसहस्रनामस्तोत्रमहामन्त्रस्य